श्री गणेशाय नमः अस्य श्रीराम रक्षास्तोत्र मन्त्रस्य बुधकौशिक ऋषिः अनुष्टुप् चन्दः श्रीसीता देवता सीताशक्तिः श्रीमद् हनुमान् कीलकम् श्रीरामचन्द्रप्रीत्यर्थ श्रीराम रक्षास्तो जपे विनियोगः ध्यानम् ध्यायेदाजानुबाहुम् धृतशरधनुषम् बद्धपद्मासनस्थम् पीतं वासोऽवसानम् नव कमलदल स्पर्धिनेत्रम् प्रसन्नम् नीरदाभम् नानालङ्कारदीप्तम् दधतमुरुजटामण्डलम् रामचन्द्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरम् पुंसा महापातकनाशनम् ध्यात्वा रामं रामम् राजीवलोचनम् जानकी लक्ष्मणो वेदम् जटा मुकुटमण्डितम् सासितूण स्वलीलया जगत्रातुम् आविर्भूतमजम् विभुम् पठेत् प्राज्ञः सर्वकामदाम् शिरोमे राघवः पातु भालम् दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्र प्रियश्रुती घ्राणम् पातुमखत्राता मुखम् सौमित्री वत्सलः जिह्वाम् पातु, पातु। कण्ठम् भरत स्कन्धौ दिव्या पातु भुजौ भग्नेश कार्मुकः करौ सीतापतिः पातु हृदयम् जामदन्यजित् मध्यम् पातु खरध्वंसी नाभिम् जाम्बवदाश्रयः सुग्रीवेशः कटी पातु सत्थिनी हनुमत्प्रभुः ऊरू पातु रक्षः कुलविनाशकृत् जानुनी सेतु कृत्पातु जङ्घे दशमुखान्तकः पादं विभीषण श्रीदः पातु रामोऽखिलम् वपुः एताम् रामबलोपेताम् रक्षाम्यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितम् राम रामेति रामभद्रेति राम रामचन्द्रेति वा स्मरन् नरो न लिप्यते मुक्तिम् च विन्दति जगच्चैत्रैकमन्त्रेण राम यः कण्ठे धारयेत्तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामेदम् यो रामकवचम् स्मरेत् अव्याहताज्ञः सर्वत्र लभते जय मङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामि रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुध कौशिकः आरामः कल्पवृक्षाणाम् विराम सकलापदाम् अभिरामस्त्रिलोकानाम् राम, राम श्रीमान्सनः प्रभुः तरुणौ रूप सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ हलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानाम् श्रेष्ठौ सर्वधनुष्मताम् रक्षः त्रायेतान्नो आत्तसच्च धनुषा विशुस्पृशा वक्षयाशु शु गनिषङ्गसङ्गिनौ रक्षणाय मम राम लक्ष्मणौ अग्रतः पतिः सदैव गच्छताम् सन्नद्धः कवची कड्गी चापबाणधरो युवा गच्छन् मनोरथोऽस्माकम् रामः पातु स लक्ष्मणः रामो दाशरथिशूरो लक्ष्मणानुचरो बली रागुत्सः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेय पराक्रमः इत्येतानि जपन् नित्यम् मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकम् पुण्यम् सम्प्राप्नोति न संशयः रामम् दुर्वादलश्यामम् पद्माक्षम् पीतवाससम् स्तुवन्ति नामभिर्दिर्न्यैः न ते संसारिणो नराः रामम् लक्ष्मण पूर्वजम् रघुवरम् सीतापतिम् सुन्दरम् काकुत्स्थम् करुणार्णवम् गुणनिधिम् प्रियम् धार्मिकम् राजेन्द्रम् सत्यसन्धम् दशरथतनयम् श्यामलम् शान्तमूर्तिम् वन्दे लोकाभिरामम् रघुकुल तिलकम् राघवम् रावणारिम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पदये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणम् भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा कृणामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणम् प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालुः नान्यं नैव जाने, जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरम् राजीवनेत्रम् रघुवंशनाथम् कारुण्यरूपम् करुणाकरं तम् श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवम् मारुततुल्यवेगम् चितेन्द्रियम् बुद्धिमताम् वरिष्ठम् वातात्मजं वानर श्रीरामदूतं शरणं प्रपद्ये पूजन्तं राम रामेति मधुरम् मधुराक्षरम् आरुह्य कविता शाखाम् वन्दे वाल्मीकि कोकिलम् आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो न माम्यहम् भर्जनं भव अर्चनं सुखसम्पदाम् तर्जनं यमदूतानाम् राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामम् रमेशम् भजे रामेणाभिहदा निशाचरचमो रामाय तस्मै नमः रामान्नास्ति परायणम् परतरम् रामस्य दासोऽस्म्यहम् रामे, रामे चित्तलयः सदा भवतु मे हो राम मामुद्धर श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् रामनाम वरानने इति श्रीबुधकौशिक विरचितम् श्रीराम रक्षास्तोत्रम् सम्पूर्णम् <laughs>